मधुमिता इदे यदि वयं नमो नमः इति वदामः तत्र मनुस्मृतौ एकः श्लोकः अस्ति अभिवादनशीलस्य नित्यं वृद्धोपसेविनः चत्वारि तस्य वर्धन्ते आयुर्विद्या यशो बलम्। यदि वयम् अभिवादनं कुर्मः नमो नमः इति वदामः तर्हि अस्माकं चत्वारि वर्धन्ते आयुः विद्या यशः बलम्। यदि सर्वे इदानीं वदन्तु नमो नमः। नमो नमः। नमो नमः स्वागतम् स्वागतम् शुभ सायं सायं महोदय। कथं सन्ति कुशलिनः स्मः। अहं कुशली अस्मि स्त्रीलिङ्गे किं भविष्यति कुशलिनी। अहं कुशलिनी अस्मि। साधु बहु सम्यक् यथा भवति खलु गृही गृहिणी कुशली कुशलिनी विद्यार्थी विद्यार्थिनी एवं। अधुना प्रार्थनां कुर्मः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। विद्यां च यस्तद् वेदो वयं सः अविद्यया मृत्युं तीर्त्वा विद्ययामृतमश्नुते। यः विद्याम् अविद्यां च जानाति पुनः अविद्यया मृत्युं तीर्त्वा विद्यया अमृतम् अश्नुते। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। अधुना 29 अत्र उपस्थिताः सन्ति। अहं सर्वेषां सर्वासां च स्वागतम् अभिनन्दनं च करोमि। सर्वे कुशलिनः सन्ति। इदानीं महोदय मल्लिका किं वदति? अस्तु वयम् अभ्यासं कुर्मः। यदा प्रश्नवाचकपदानि भवन्ति कः का किं कदा कति कुत्र कुतः एतानि प्रश्नसूचकानि पदानि वयं पठितवन्तः। वाक्यं तथा प्रश्नान् सूचयन्तु। अहं वाक्यं वदामि कानिचन। एते शिक्षकाः सन्ति। प्रश्न किं भवेत्? एते के सन्ति? एते के सन्ति। साधु। एतानि चित्राणि सन्ति। एतानि कानि सन्ति। सत्यं। 6 वादने सूर्योदयः भवति। कदा सूर्योदयः भवति?
मम कर्णद्वयम् अस्ति भवतः कोटि कर्णद्वयः कति भवतः कर्णाः कोटि सन्ति कर्णः सन्ति भवतः कर्णद्वयः कति इदानीं यथा एकं श्लोकम् उक्तवान् अभिवादनशीलस्य नित्यं वृद्धोपसेविनः चत्वारि तस्य वर्धन्ते आयुर्विद्या यशो बलं कति अभिवादनशीलस्य कति वर्धन्ते अभिवादनशीलस्य जनस्य कति वर्धन्ते चत्वारि वर्धन्ते चत्वारि आयुः विद्या यशः बलं च चत्वारि वर्धन्ते पुनः वदन् अभिवादनशीलस्य वदन्तु अभिवादनशीलस्य नित्यं वृद्धोपसेविनः चत्वारि तस्य वर्धन्ते आयुः विद्या यशः बलम् आयुः यः जनः अभिवादनं करोति प्रणमति नमति पुनः गुरुजनानां पितुः मातुः सेवां करोति तस्य चत्वारि वर्धन्ते आयुः वर्धते विद्यां प्राप्नोति यशः मिलति पुनः बलं च वर्धते अतः अभिवादनं करणीयम् प्रणामः करणीयः अस्तु पुस्तकानि पुस्तकालये सन्ति अत्र का प्रश्नः पुस्तकानि कुत्र सन्ति अहं नगरतः आगच्छामि अहं कुतः आगच्छामि भवान् कुतः आगच्छति अद्य एक नूतन आगत देवव्रत वार् देवव्रत अस्ति वा अत्र महोदय अद्य प्रथमवारम् आगतवान् इति मन्ये नहीं मम अद्य प्रथमदिवसः अहं जानामि भवतः परिचयं वदतु मम नाम देवव्रतः अहं मम पितुः नाम रवीन्द्रनाथवरः अहं विद्यासागर विश्वविद्यालयतः स्नातकोत्तरं कृत्वा अधुना अहं शिक्षाशास्त्रीं करोमि कुत्र शिक्षाशास्त्रीं करोति नारायणगढ़ इति कॉलेजे महाविद्यालये कुत्र निवसति अहं पूर्वमिदनापुर जिलायाः एग्रा इति स्थाने पूर्व नागपुर मण्डलस्य इति स्थाने निवसामि बहु सम्यक् धन्यवादः महोदय सत्यम् अत्र प्रश्नवाचक पदानाम् अभ्यासः जातः पुनरपि क्रियापदानाम् इत्युक्ते वर्तमानकालस्य क्रियापदमस्ति यथा स गच्छति अहं गच्छामि पठति पठामि अहम् एकं वाक्यं वदामि अशुद्धं चेत् शुद्धं कुर्वन्तु अहं यं पृच्छामि सर्वे म्यूट् कुर्वन्तु अहं पृच्छामि स एव वदिष्यति ते विद्यालयं गच्छति वाक्यं शुद्धं वा अशुद्धम् इदानीं वदतु ऋषिका ते विद्यालयं गच्छति शुद्धं वा अशुद्धम् अशुद्धं शुद्धं वदतु ते विद्यालयं गच्छन्ति
हाँ इदानीं दीपाञ्जना वदति साधु बहु सम्यक् अस्तु वयं वयं धनं ददामः वयं धनं ददामः रीना सामल वदतु वाक्यं शुद्धं वा अशुद्धं शुद्धम हाँ शुद्धम शुद्धं वा अशुद्धं शुद्धम अशुद्धं शुद्धं नास्ति पुनः रीना वयं धनं ददामः वतन आं महोदय वदतु एतत् शुद्धं वा वाक्यम् अशुद्धं वदतु वयं धनं ददामः ददामि न वाक्यं वयं- शुद्धं वा अशुद्धं शुद्धमेव शुद्धमेव नहीं शुद्धं नास्ति धनानि ददामः दद्मः धनं दद्मः हाँ वयं धनं दद्मः अहं ददामि वयं दद्मः ददामः न भवति दद्मः अस्तु अहं वयं संस्कृतं जानामः शुद्धं वा अशुद्धं अशुद्धं वाक्यम् अशुद्धं वा शुद्धं करोतु वाक्यम वयं शुद्धं संस्कृतं जानीमः हाँ जानीमः साधु बहु सम्यक् अच्छा ते ते पुस्तकं ददन्ति ते पुस्तकानि ददन्ति वाक्यं शुद्धं वा अशुद्धं अशुद्धं शुद्धं किं ददति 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 साधु ते पुस्तकं ददति अत्रन्ति न भवति अस्तु पुनः वाक्यं वदामि पश्यतु अहं नाम निरञ्जनः वाक्यं शुद्धं वा अशुद्धं हाँ मम नाम निरञ्जनः अहं नेत्रद्वयम् अस्ति शुद्धं वा अशुद्धं मम नेत्रद्वयम् अस्ति अस्ति मम पित्रस्य नाम गोविंद मम पित्रस्य नाम वाक्यं शुद्धं वा अशुद्धं साधु पितुः नाम वा जनकस्य नाम अस्तु स पश्यति स द्रक्ष्यति भविष्यत्काले अस्तु इदानीं अहं वाक्यं वदामि भविष्यत्कालं स्मरन्तु यथा पठति पठिष्यति स पठति स पठिष्यति ते पठिष्यन्ति इदानीं वाक्यं वदामि अहं पत्रं लिखिष्यामि अशुद्धं वाक्यम् शुद्धं किम् अहं पत्रं लेखिष्यामि अहं पत्रं लेखिष्यामि अहं मन्दिरे गच्छामि मन्दिरे गच्छामि मन्दिरं गच्छामि साधु सः तत्रतः आगच्छति सः तत्रतः आगच्छति वाक्यं शुद्धं वा अशुद्धं सः ततः आगच्छति तत्रतः भवती कुत्रतः आगच्छति भवती कुतः कुतः आगच्छति साधु बहु सम्यक् अहं नाटकं दर्शिष्यामि अहं नाटकं दर्शिष्यामि शुद्धं वा अशुद्धं अशुद्धं वाक्यम् द्रक्ष्यामि माता श्वः माता भोजनं पचिष्यति पचति पचिष्यति शुद्धं वा अशुद्धं मौसमी वदतु मौसमी वदतु माता भोजनं पचिष्यति शुद्धं करोतु माता भोजनं
पक्ष्यामि पक्ष्यति माता पक्ष्यामि न भवति अहं पक्ष्यामि माता पक्ष्यति हाँ माता भोजनं पक्ष्यति अहम् अहं गुरुं नमिष्यामि अहं गुरुं नमिष्यामि शुद्धं वाक्यं अहं गुरुं नमिष्यामि अहं गुरुं नमिष्यामि दीपांजना अहं गुरुं नमिष्यामि हाँ नमिष्यामि अहं जलं पिबिष्यामि अहं जलं पास्यामि अहं जलं पास्यामि बहुत समीचीनम् एवं वयं जलं पास्यामः अहं पास्यामि वयं पास्यामः यदा यदा अहम् अभ्यासं करिष्यामि तदा शुद्धं संस्कृतं वदिष्यामि एकं वाक्यं वदन्तु यदा तदा यदा अहं शुद्धं संस्कृतं बोधिष्यामि तदा अहं संस्कृतेन वार्तालापं करिष्यामि सत्यं भवति इदानीम् अधुना संस्कृतं सरलं शुद्धं वदति पुनः अभ्यासं करोतु अस्तु कुनामि कुनामि वदतु एकं वाक्यं यदा तदा यदा कुनामि संस्कृतं वदति वदिष्यति तदा आनन्दः आगमिष्यति मधुमिता मधुमिता वदतु यदा अहं विद्यालयं गमिष्यामि तदा अहं पठिष्यामि सम्यक् अस्ति यदा तदा यदा सः सत्यं वदिष्यति तदा माता तं न दण्डयिष्यति साधु बहु सम्यक् यदा भवती गृहकार्यं करिष्यति तर्हि माता प्रसन्ना भविष्यति यदा भवती गृहकार्यं करिष्यति तर्हि माता प्रसन्ना भविष्यति सत्यं यदा तदा वदतु मल्लिका महोदय यदा सूर्यः उदयति तदा विहगाः कुजिष्यन्ति विहगाः उदयिष्यन्ति आमां कुजयिष्यन्ति एवं सोमश्री घोष वदतु एकं वाक्यं यदा कोरोना प्रकोपः सीमितः भवति तदा वयं पुनराय महाविद्यालयं गमिष्यामि सीमितः भविष्यति यदा कोरोना कालः समाप्तः भविष्यति यदा कोरोना कालः समाप्तः भविष्यति तदा वयं पुनः वदतु एकवारं सोमश्री यदा कोरोना कालः समाप्तः भविष्यति तदा वयं पुनराय महाविद्यालयं गमिष्यामि वयं गमिष्यामः यदा यदा हि धर्मस्य का श्लोकं जानाति वदतु अहं जानामि महोदय अहं जानामि नाम वदतु सा वदतु यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतं धर्म संस्थापनार्थाय संभवामि युगे युगे इदानीं वाक्यं वदतु यदा अधर्मः भवति तदा भगवान् अवतरति यदा अधर्मः भवति तदा भगवान् अवतरति यदा यदा तदा पुनः एकं श्लोक यदा संगरते चायं कुर्मो अङ्गानिव सर्वश इन्द्रियाणि इन्द्रियार्थेभ्य तस्य प्रज्ञा प्रतिष्ठिता अत्र ऋषिका एकं श्लोकं वदतु श्रुति विप्रतिपन्ना ते वदतु श्रुति विप्रतिपन्ना ते
यदा स्थास्यति निश्चला समाधावचला बुद्धिस्तदा বুদ্ধিস্তদা যোগম বাপস্যসি হচ্ছে না স্যার এটা श्रुति विप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिः तदा योगमवाप्स्यसि योगम अवाप्स्यसि যোগম অবাপ্স্যসি यदा बुद्धि निश्चला स्थास्यति यदा बुद्धि निश्चला स्थास्यति तदा योगम अवाप्स्यसि पुनः प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्नेवात्मना तुष्टः स्थितप्रज्ञो तदा उच्यते यदा तदा यदा अहं कार्यं करोमि तदा प्रसन्नः भवामि यदा तदा तथैव अस्ति यदि तर्हि यदि विद्युत् भविष्यति तर्हि व्यजनं चलिष्यति यदि तर्हि इदानीं वदतु यदि तर्हि महोदय वदामि वदतु यदि अधुना भवतः निकटे समयः अस्ति तर्हि चलतु साधु बहु सम्यक् मम निकटे समयः अस्ति आगच्छतु चलिष्यामः अस्तु पुनः कोयल वदतु कोयल यदि तर्हि यदि अभ्यासं करिष्यति तर्हि संस्कृतं वदिष्यति स्वयं अहमिति योजयित्वा वदतु यदि महोदय यदि अहम् आत्मसंयमं करोमि तर्हि मम जीवने साफल्यं भविष्यति तो करोमि जागे करिष्यामि वदतु भविष्यत्काले पुनः वदतु एकवारं यदि अहम् आत्मसंयमं करिष्यामि तर्हि मम जीवने साफल्यं भविष्यति साधु बहु सम्यक् यदि सत्यं वदिष्यति तर्हि पुण्यं मिलिष्यति यदि परिश्रमं करिष्यति तर्हि सफलः भविष्यति यदि तर्हि पुनः वदतु वाक्यं पुनामि यदि अहम् उत्तमं पठिष्यामि तर्हि भवान् प्रसन्नः भविष्यामि भविष्यति भविष्यात् यदि भवती बहु सम्यक् पठिष्यति तर्हि भवत्याः पिता प्रसन्नः भविष्यति सम्यक् एवं यदि पुनः मधुमिता यदि लेखनी अस्ति तर्हि अहं लिखामि यदि टिप्पणी उद्घाटितः भविष्यति तर्हि अहं गमिष्यामि तत्र वदतु मधुमिता अहं वदामि महोदय वदतु यदि तत्र धूमः अस्ति तर्हि तत्र वह्निः अस्ति सम्यक् यदि तत्र धूमः अस्ति तर्हि वह्निः अस्ति सम्यक् पुनः यदि भवान् पठिष्यति परीक्षायाम् उत्तीर्ण भविष्यामि अहं के लिए यदि परिश्रमं करिष्यामि उत्तीर्ण वदतु यदि यदि भवत्याः संस्कृतं वदिष्यन्ति तर्हि आनन्दः आगमिष्यति यदि तर्हि यदि अहं विद्यार्जनं करिष्यामि तर्हि जीवने सुखम् अर्जयिष्यामि वैशाखी वद सम्यक् पुनः इदानीं वदतु दीपाञ्जना यदि अहं पठिष्यामि तर्हि मम माता पिता प्रसन्नः भवति भविष्यतः माता च पिता च माता पितरौ प्रसन्नौ भविष्यतः एवं द्विवचनं भवति अस्तु
पुनः पुनः बुलति न बुलति। यदि विद्युत् अस्ति तर्हि व्यजनं चलति। चलिष्यति। यदि विद्युत् भविष्यति तर्हि व्यजनम्। अत्र भविष्यत् काले वदन्तु तर्हि सम्यक् भवति। यदि वृष्टिः भविष्यति तर्हि कृषकाः प्रसन्नाः भविष्यति। एवं यदि यदि अहं राष्ट्रपतिः भविष्यामि संस्कृतं राष्ट्रभाषां करिष्यामि। अवगतम्? यदि अहं राष्ट्रपतिः भविष्यामि तर्हि संस्कृतं राष्ट्रभाषां करिष्यामि। वदन्तु। पुनः गगन महोदयाः पुनः यदि तर्हि का वदिष्यति? मल्लिका मल्लिका यदि अहं परिश्रम करिष्यामि तर्हि सफलता भविष्यामि। नहीं, यदि अहं परिश्रमं करिष्यामि तर्हि सफला भविष्यामि। पुनः वदतु। यदि अहं परिश्रमं करिष्यामि तर्हि सफला भविष्यामि। साधु, बहु सम्यक्। यदि यदि अहं संस्कृतं बोधितुं प्रयासं करिष्यामि तर्हि अहं सर्वान् जनान् पाठयिष्यामि। साधु, भवती प्रयासं यदि प्रयासं करिष्यति तर्हि सफला भविष्यति। यदि लेखनी भविष्यति तर्हि अहं लेखिष्यामि। यदि अहं भोजनं वदतु। यदि अहं शिक्षिका भविष्यामि तर्हि माता प्रसन्नं भविष्यति। यदि अहं कोलकाता नगरं गमिष्यामि तदा दक्षिणेश्वर मन्दिरं द्रक्ष्यामि। एवं यदि तर्हि यदि अहं पुरी नगरं गमिष्यामि तर्हि जगन्नाथ मन्दिरं द्रक्ष्यामि। यदि तर्हि पुनः तथैव अस्ति। यथा तथा यथा कर्म तथा फलम्। यथा कर्म तथा फलम्। यथा धर्मः यथा राजा तथा प्रजा। यथा धर्मः तथा जयः। यथा धर्मः तथा जय। पुनः यथा तथा यथा ज्ञानं तथा विद्या तथा शिष्याः। सत्यं। यथा कर्म करिष्यति तथा फलं प्राप्स्यति। यथा कर्म तथा फलम्। एकमेकं वाक्यं वदतु। यथा देश तथा भाषा यथा राजा तथा प्रजा यथा भूमि तथा तोयम यथा बीजं तथाङ्कुरः। गायन्तु। का वदिष्यति श्लोकम्? अहं वदामि। वदतु। यथा देश तथा भाषा यथा राजा तथा प्रजा यथा भूमिस्तथा तोयं यथा बीजं तथाङ्कुरः यथा खनित्रेण नरो वार्यम् अधिगच्छति यथा गुरुगतां विद्यां शुश्रूषुरधिगच्छति यथा नदी नदः सर्वे सागरे यान्ति संस्थितिं तथैवाश्रमिणः सर्वे गृहस्थे यान्ति संस्थितिं यथा काष्ठमयी हस्ति यथा चर्ममयो मृगः ब्राह्मणस्त्वनधियानस्त्वयस्तेनामधारकाः यथा चतुर्भिः कनकं परीक्षते
निर्घर्षण छेदन ताप ताडनैः तथा चतुर्भिः पुरुष परीक्ष्यते कुलेन सुशीलेन गुणेन कर्मणा यथा चित्तं तथा वाच यथा वाचस्तथा क्रियाः चित्ते वाचि क्रियायां च साधूनाम् एकरूपता। भवती बहु शीघ्रं गीतवती, अभ्यासं करोतु, बहु सम्यक्। पुनरपि अयं श्लोकः यथा काष्ठमयी हस्ति यथा चर्ममयो मृगः ब्राह्मणस्तो अनधीयान त्रयस्ते नामधारकाः। इदानीं यथा तथा पर श्लोकं वदतु, मौसमी दृष्ट्वा वदतु। यथा नदी नदा सर्वे, एकं श्लोकं वदतु। नदी नदाः सर्वे सागरे यान्ति संस्थिताम् तथैवाश्रमिणः सर्वे गृहस्थे यान्ति संस्थिताम्। यथा सर्वाः नद्यः सागरं गच्छन्ति तथैव सर्वे आश्रमिणः गृहस्थे यान्ति। ये चत्वार आश्रमाः सन्ति, सर्वेषु आश्रमेषु गृहस्थाश्रमः श्रेष्ठः अस्ति। पुनरपि का गास्यति वदतु। कोयल यथा तथा, कोयल अद्य न वदति किमपि, पुनामि। वदतु कोयल। आं महोदय गायामि। कोयल वदतु। गायतु, कथमस्ति। यथा देशस्तथा भाषा यथा राजा तथा प्रजा यथा भूमिस्तथा तोजं यथा बीजं तथा अंकुरो। बहुत शीघ्रं करोतु, शनैः मन्दं गायतु। यथा देश तथा भाषा यथा राजा तथा प्रजा। पुनः एकवारं गायतु। यथा देश तथा भाषा यथा राजा तथा प्रजा यथा भूमिस्तथा तोयं यथा भूमिस्तथा। यदि संधि विच्छेदं कुर्मः, यथा भूमिः तथा न तु मेलयित्वा यथा भूमिस्तथा तोयं यथा बीजं तथा अंकुरः। यथा बीजं भवति तथा अंकुरः भवति। यथा पिता तथा पुत्रः यथा तथा। मिताली मंडल वदतु। मिताली। महोदय आं गायामि। गायतु। यथा देशस्तथा भाषा यथा राजा तथा प्रजा यथा भूमिस्तथा तोयं यथा बीजं तथा अंकुरः यथा खनित्रेण नरो बाल्याधिगच्छति तथा गुरुगतं विद्या शुश्रूषुरधिगच्छति। शुश्रूरोधिगच्छति यथा नदी तदा सर्वे सागरे जन्ति संस्थितिम् तथैवाश्रमिणः सर्वे गृहस्थे जन्ति संस्थितिम्। बहुत सम्यक। हस्ति यथा चर्ममयो मृग ब्राह्मणस्तनधियानस्त्रयोस्ते नामधारकाः यथा चतुर्भिः कनकं परीक्ष्यते निघर्षण छन्देन तापताडनोई। एकवारम् अहं श्लोकं गायामि, पश्यतु। अत्र यथा चतुर्भिः कनकं परीक्ष्यते निघर्षणच्छेदन तापताडनैः तथा यथा
यथा चतुर्भिः कनकं परीक्षते निघर्षण छन्देन नापताडनै छेदन तापताडनी, निघर्षण छेदन तापताडनी। तथा चतुर्भिः पुरुषः परीक्षते कुलेन शीलेन गुरेण कर्मणा। अत्र किं छन्दः? अत्र वसंत तिलका अनुष्टुप् छन्द न वसंत तिलका अनुष्टुप् छन्द नास्ति। क वदति अनुष्टुप् छन्द वदन्? अत्र एतत् अनुष्टुप् नास्ति, एतत् अस्ति वसंत तिलका। 14 अक्षराणि भवन्ति। यथा चतुर्भिः कनकं परीक्ष्यते निघर्षण छेदन तापताडनै तथा चतुर्भिः पुरुषः परीक्ष्यते कुलेन शीलेन गुणेन कर्मणा। एवं गायतु एकवारं वतन्। यथा चतुर्भिः कनकं परीक्षते निर्घर्षणच्छेदन तापताडनै तथा चतुर्भिः पुरुषः परीक्षते कुलेन शीलेन गुणेन कर्मणा। यथा कनकः परीक्ष्यते चतुर्भिः तथैव पुरुषः कुलेन शीलेन गुणेन कर्मणा परीक्ष्यते। यथा तथा। प्रतिदिनं श्लोकस्य अभ्यासं कुर्वन्तु। इदानीं पश्यतु च च च इति च प्रयोग। च इत्युक्ते अत्र कर्णद्वयं नासिका मुखम् उपनेत्रं नेत्रद्वयं च सन्ति। अहं फलं रोटिकां रसगोलकं च खादामि। एवं एकमेकं वाक्यं वदन्तु। च मम गृहे माता पिता भ्राता भगिनी च सर्वे सन्ति। बहु सम्यक्। पुनः च क वदति? च राम लक्ष्मण सीता च वनं गच्छति। गच्छन्ति। 3 बहुवचनं। राम लक्ष्मण सीता च वनं गच्छन्ति। एवं पुनः अहं गृहे च संस्कृतं पठामि लिखामि च। सत्यं। पुनः च देवालयस्य पुरतः उद्यानं वृक्षं फलं च अस्ति। सन्ति। देवालयस्य पुरतः वृक्षाः फलं पत्राणि च सन्ति। एवं च सः अहं पुस्तकं पठामि पत्रं लिखामि च। पत्रं लिखामि। अत्र पुनामि मधुमिता मल्लिका मिताली ऋषिका वतन मौमिता च सन्ति। एवं च अहं मात्रा पित्रा मात्रा पित्रा अहं मात्रा पित्रा भ्रात्रा भगिन्या सह च वनं गच्छामि। वनं किमर्थं गच्छति? इदानीं समयः अस्ति, वनं न गच्छतु। अस्तु, तत्र भ्रमणार्थं गच्छति। पुनः सः प्रयोगः इदानीम् अस्ति, च प्रयोगं कुर्मः। च अस्तु। पुनः अस्ति वा अथवा सः गच्छति अथवा अहं गच्छामि, वा सः गमिष्यति अथवा अहं गमिष्यामि।
मिताली वदतु वा मौमिता वदतु वा वा इति एकमेकं वाक्यं वदतु वा अहं वदामि वा ऋषिका वदति वदिष्यति सत्यं पुनः वा इति त्वम् अहं वा गच्छामि अत्र द्विवचनं न भवति पश्यतु त्वम् अहं च किं भविष्यति त्वम् अहं च गच्छामि भवति वा गच्छावः वा गच्छामः शुद्धं किम् गच्छावः त्वम् अहं च गच्छावः आवाम त्वम् अहं स च गच्छामः परंतु त्वम् अहं स च गच्छामः परंतु त्वम् अहं वा स गच्छति वा अवगच्छन्ति वा न अवगच्छन्ति बा प्रयोगं भवति चेत् एकवचनं भवितुं शक्नोति बहुवचनं भवितुं शक्नोति तत्र अत्र च इति समाहारे सर्वे मिलित्वा यथा अहं पुनः वदामि पश्यतु अहं रोटिकां शाकं फलं च खादामि अहं रोटिकां वा फलं खादामि वा रोटी खादामि वा फलं खादामि एकं खादामि अवगच्छति स गच्छति अहं वा गच्छामि बस अवगतम् एवं वा इति वाक्यं वदतु वा नरः नारी वा आगच्छतु नरः नारी वा आगच्छतु अत्र द्विवचनं किमर्थं न भवति एका एका एवं वदामः चेत् नारी नर च आगच्छतः यदि च प्रयोगं कुर्मः तर्हि द्विवचनं बहुवचनं भवति च इति मिलित्वा वा इति रामः मिष्टान्नं खादिष्यति वा रसगोलकं खादिष्यति साधु बहु सम्यक् वा अथवा वा इति पुनः अपि अहम् आम्र कदली फलं च खादामि दुग्धम् अपि पिबामि च वो अपि च रामः गोविन्दः गोपालः च गमिष्यन्ति अहम् अपि गमिष्यामि च अपि वदन्तु अपि माता मातुलालये गमिष्यामि अहमपि गमिष्यामि माता मातुला गमिष्यति अहमपि गमिष्यामि पुनः वदतु माता मातुलालये गमिष्यति अहमपि गमिष्यामि अत्र के सन्ति अत्र चित्रे पश्यतु चित्रे के सन्ति बालकाः अत्र चित्रे सुरेशः कोई देख चित्रे अत्र चित्रे सुरेशः महेशः सुरेशः महेशः राजेशः धनेशः च पुस्तकं पठन्ति सत्यं राजीव एकं वाक्यं वदतु राजीव राम लक्ष्मण भरत च गमिष्यति अहम अपि गमिष्यामि स्व अहम सा च विद्यालयं स्व अहम सा च विद्यालयं गमिष्यामः च सर्वे संस्कृतं बोधिष्यन्ति अहमपि संस्कृतं बोधिष्यामि साधु अहमपि पुनः अस्ति एकं पदम् अतः अत्र भोजनम् अस्ति अतः अहं खादामि अत्र लेखनी अस्ति
अतः अहम लिखामि। अतः माता भोजनं पक्ष्यामि अतः वयं खादिष्यामि। हाँ, माता भोजनं पक्ष्यति। पक्ष्यति। वदतु। माता भोजनं पक्ष्यति अतः वयं खादिष्यामि। खादिष्यामः। खादिष्यामः। अतः विद्युत् अस्ति। महोदय अतः वृष्टिः न भवति, अतः अहं विश्वविद्यालयं गमिष्यामि। हाँ, अतः प्रथम प्रयोग वृष्टिः न भवति, अतः अहं महाविद्यालय विश्वविद्यालयं गमिष्यामि। एवं लेखनी अस्ति, अतः लिखामि। एवं मध्ये योगः करणीयः। एकं वाक्यं पुनः द्वितीय वाक्यं मध्ये अतः। रोगः अस्ति, अतः चिकित्सालयं गमिष्यामि। एवं एकं वाक्यं वदतु। प्रतिमा अतः। अहं वदतु। अहं वदामि महोदय। हाँ, वदतु। अत्र दुग्धमस्ति अतः अहं पिबामि। अस्यामि वा पिबामि। साधु, बहु सम्यक्। पुनः इदानीं संस्कृतवर्गः चलति अतः अहं संस्कृतं वदामि। अतः सत्यं। पुनः पश्यतु, वा प्रयोगस्य श्लोकः अस्ति। एक देवो केशवो वा शिवो वा एको देवो केशवो वा शिवो वा एकं मित्रं भूपतिर्वा यतिर्वा एको वासः वतने वा वने वा एका नारी सुंदरी वा दरी वा इति श्लोकं कः गास्यति? श्लोकं वदतु। अद्य ऋषिका किमपि न वदति। अस्ति वा नास्ति अत्र? अहं वदामि महोदय। हाँ, वदतु श्लोकं। च उपरि श्लोकम् अस्ति। पश्यतु। अयं च नृपं च शार्दूलं वराटं बालकं तथा परस्वानं च मूर्खं च सप्त सुक्तान् हाँ, वदतु एकं श्लोकम्। पादो दूरगामी च साक्षात् न पंडितः मुखः स्फुटवक्ता च जो जानाति स पंडितः। एतत् पहेलिका अस्ति। वदतु कः स? प्रतिमा। एवं एतत् पत्रः इति भवति। पत्रं, तत्र समपत्रं। सन्देशं सन्देशः तु मिष्टान्नं भवति कोलकातायां। नहीं संवादं वार्ता। संवादपत्रं, पोस्ट कार्ड, एन्वलप्, कोई किमपि समपत्रं पत्रम् अस्ति। एवम् अस्तु। पुनः अस्ति एव सत्यम् एव जयते। सत्यम् एव, एषा एव लेखनी। एव शिबिरस्य वर्गस्य संयोजकः गगन महोदय एव इति वाक्यम् एव लिखितवान्। वदतु। हाँ, सौमित्र पात्र एव इति वाक्यं वदतु। एव महोदय लता मंगेशकर एव गायिका। किं अर्जुनः एव धनुर्धरः। अर्जुन एव धनुर्धरः। अहमेव मल्लिका। अहमेव मल्लिका। हाँ, सत्यम्। अहमेव संस्कृत वर्गे उपस्थामि। अन्ये न पठन्ति। अहमेव
नरेंद्र मोदी एव भारतस्य प्रधानमंत्री। हाँ एव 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 इति पुनः सीता त्वमेव एव माता जनकस्य पुत्री। श्लोकं का जानाति वदतु त्वमेव माता एव इति अहं जानामि महोदय। हाँ वैद्य गायतु त्वमेव माता च पिता च त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। हाँ इदानीं ऋषिका वदतु त्वमेव माता च पिता च त्वमेव बन्धुश्च सखा त्वमेव त्वमेव शुद्धमस्ति विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। अत्र च प्रयोगः अस्ति मयूर एव राष्ट्रीय पक्षी एव त्वमे अत्र त्वमेव माता अत्र किं छन्दः उपेन्द्र वज्र छन्दः भवति त्वमेव माता च पिता त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव सर्वं मम देव देव। पुनः गायन्तु एकवारं किञ्चित् भिन्नम् अभवत् त्वमेव माता च पिता च त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम मम देव देव। देव। इदानीं क गास्यति का गास्यति एका गायतु सर्वे म्यूट् कुर्वन्तु। मम गायतु। अहं गायामि गायतु त्वमेव माता च पिता च त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। एव एव इति भवति एवं पुनः पुनः क वदति अहं वदामि महोदय। वदतु एव इति अत्र अत्र एका कथा अस्ति
शिविरम रोचते न वा? बहु रोचते है ना? अच्छा, अस्तु, संस्कृतं पठित्वा वयं किं करिष्यामः? संस्कृतं पठित्वा वयं संस्कृतेः रक्षणं करिष्यामः। वयं विश्वजनीनाः संसारस्य भविष्यामः। पश्यतु, अयं निजः परो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम्। संस्कृतं पठित्वा वयं संपूर्णं संसारं कुटुम्बकम् इति चिन्तयिष्यामः। वयं किं करिष्यामः? अयं मम, अयं तव, अयं महोदय, किमपि न श्रूयते महोदय? हरि ओम महोदय। श्रूयते वा? अस्तु, मध्ये व्यवधानः आगतः। व्यवधानम् अस्तु। संस्कृतं पठित्वा वयं संसारस्य भविष्यामः। यतोहि ध्वनिः आगच्छति वा? सम्यक् आगच्छति। अस्तु, समीचीनं। संस्कृतं तु भाषा अस्ति, न विषयः। अतः यदि वयं संस्कृतं जानीमः तर्हि अस्माकं प्राचीनं साहित्यं सम्पूर्णं किं किं? चत्वारः वेदाः, ब्राह्मणग्रन्थाः, आर्यणकग्रन्थाः, उपनिषदः, वेदाङ्गसाहित्यं, रामायणं, महाभारतं, दर्शनम्, आयुर्वेद, नाटकं, महाकाव्यं, कथा, आख्यायिका, गद्यं, पद्यं, सर्वं यत्किमपि अस्माकं प्राचीनसाहित्यम् आसीत् तत्सर्वं वयं पठितुं पारयामः। अतः संस्कृतं तु अस्माकं गौरवम् अस्ति। संस्कृतं किं शिक्षयति? कि संस्कृतं पठित्वा अस्माकं हृदयं विशालं भवेत्। यः मम तव एवं करोति स जनः संस्कृतस्य प्रचारं न कर्तुं पारयति। संस्कृतस्य सम्यक् प्रेरणां न ददाति। पश्यन्तु सर्वे बालकाः, वेदेषु अपि कथं मन्त्रः विद्यते? ॐ यथेमां वाचं कल्याणीम् आवदानि जनेभ्यः ब्रह्मराजन्याभ्यां शूद्राय चार्याय च स्वाय चारणाय च प्रियो देवानां दक्षिणायै दातुरिह भूयासम् अयं मे कामः समृद्ध्यताम् उपमादो भवतु उपमादो नमतु। ओम पश्यन्तु, जो वेदवाणी अस्ति यत् सा कल्याणी वर्तते। कस्य कल्याणं करोति? सर्वेषां जनानां, ब्राह्मणस्य, क्षत्रियस्य, शूद्रस्य, वैश्यस्य, स्वस्य परस्य च जनस्य। पश्यन्तु, वयं कथयामः अथवा जनाः कथयन्ति कि शूद्रेभ्यः
संस्कृत वेद मंत्रान् न श्रावयन्तु परम एवं न यदा वेद मंत्रः स्वयं कथयति कि शूद्राय चार्याय च, शूद्र भी सुने और वैश्य भी सुने। ऋषि किं कथयति कि एषा यत् कल्याणमयी वाणी वेदवाणी अस्ति तस्य अहं प्रचारं करोमि। केषां कृते? ब्राह्मण, क्षत्रिय, शूद्र और वैश्य। स्व पर एषा वाणी ईदृशी अस्ति कि सर्वे जनाः तां शृण्वन्तु, स्वीकुर्वन्तु। अतः स्त्री भवतु शूद्र भवतु केषां कृते अपि धर्मशास्त्राणां वेदानां निषेधः न विद्यते। अस्माकं संस्कृतिः तु बहु विशाला अस्ति। कीदृशी? विश्ववारा संस्कृतिः वेदेषु लिखितम् अस्ति। एषा विश्ववारा प्रथमा संस्कृतिः। विश्वस्य प्रथमा संस्कृतिः का? भारतीयाः संस्कृतिः, आर्याः संस्कृतिः एवं। तो ये जनाः एवं कथयन्ति, जय महाराष्ट्र, जय बंगाल, जय राजस्थान, पुनः चिन्तयन्तु जय भारतम् इति कः कथयिष्यति? वयं किं कथयिष्यामः? जय भारतम्। गीतवन्तः न सर्वप्रथमं भारतं भारतं भवतु भारतम्। स्मरन्ति सर्वे वा न? आं महोदय। आं महोदय। अस्तु, बहु समीचीनम्। आं महोदय। आं महोदय। बहु समीचीनं, बहु समीचीनम्। अतः भवन्तः सर्वे सावधानतया संस्कृतम् अवगच्छन्तु, पठन्तु। यतोहि संस्कृतस्य पठनेन सर्वाः तु भारतीयाः भाषाः एवं अन्यच्च सर्वाः विदेशीयाः भाषाः अपि अवगन्तुं शक्नुवन्ति। यतोहि संस्कृतं तु विश्वस्य माता अस्ति। विश्वस्य भाषाणां, समस्त भाषाणां माता का, जननी का संस्कृतम्। यदि यथा बंगाल मध्ये पानी किं कथ्यते? जल। किं भवति अत्र? जलम। राजस्थाने किं कथयन्ति? पानी। तो पानीयम्। कुत्रापि नीरम्। एवं यः संस्कृतं जानाति स सर्वं जानाति, स सर्वं पठितुं शक्नोति। अतः भवन्तः ये छात्राः संस्कृतं पठन्ति ते बहु सौभाग्यशालिनः। मम तु तेषां कृते आशीर्वादः अस्ति यत् सर्वे सम्यक्तया संस्कृतं पठन्तु, अवगच्छन्तु और संस्कृतस्य कृते कार्यं कुर्वन्तु। नमो नमः। नमो नमः। नमो नमः। नमो नमः। नमो नमः। अद्य धन्यवादः। अस्माकम् अहोभाग्य भातृयानां दर्शनम् अभवत्। वयं सम्भाषणवर्ग पक्षतः लोकभाषा प्रचार समिति पक्षतः हार्दिक धन्यवादम् अर्पयामः। सर्वं कुशलम् अस्तु। सम्यक्। किञ्चित् सुमन्त महोदय किमपि वदति स्म। सुमन्त महोदय। महोदय, महोदयाभिः यत् कथितं तत् सत्यम् अस्माभिः सर्वैः स्मर्तव्यमेव यत् वेदेषु संस्कृतस्य एकवारं सुमन्त महोदय मुखं दर्शयतु। चित्रं भवतः चित्रं नागच्छति। इदानीं वीडियो चालयतु। वीडियो दृश्यते? न तत्तु ध्वनिः आगच्छति। दृश्यते वा? तस्य चित्रं दृश्यते। अस्तु महोदय, मया वीडियो आन् कृतमस्ति। अस्तु, वदतु। भवद्भिः द्रष्टुं न शक्यते, किन्तु
महोदयाभिः संस्कृतविषये नमो नमः। आम् अधुना दृश्यते महोदय? दृश्यते दृश्यते सम्यक्तया दृश्यते। हा अस्तु महोदयाभिः यदुक्तं संस्कृतविषये तत् अस्माभिः संस्कृतसेवकैः सर्वैः सदा स्मर्तव्यम् अस्ति। संस्कृते विशेषतः वेदे संस्कृतस्य यत् तथ्यं निहितमस्ति तत् सर्वैः ज्ञेयं भवति। किञ्च संस्कृतस्य पठनेन सदा संस्कृतकथनेन देशस्य संस्कृतिः अपि रक्षणीया भवति। एवं प्रकारेण अस्माकं ये छात्राः संस्कृतस्य छात्राः सन्ति विशेषतः ते यदि सर्वे सर्वा वा संस्कृतेन वार्तालापं कर्तुं शक्नुवन्ति तर्हि संस्कृतस्य महान् लाभः भवति। समस्या का इत्युक्ते पश्चिमबङ्गे सर्वे छात्राः प्रायः संस्कृतं पठन्ति परन्तु संस्कृतभाषया वार्तालापं कर्तुं न शक्नुवन्ति इति खेदस्य विषयः। अतः भवद्भिः लोकभाषा प्रचार समिति पक्षतः यत् आयोज्यते तत् यदि इतोपि भवति तर्हि संस्कृतस्य छात्राणां कृते लाभाय अस्ति इत्येव। श्रूयते वस्तुतः महोदय भवतः म्यूट् अस्ति। अभ्यासं कुर्वन्ति बहु सम्यक् एव। मम अभ्यासः आवश्यकः वर्तते। अस्तु नमो नमः। अत्र डॉक्टर सदानंद दीक्षित महोदय अस्माकं गुरुचरणाः सन्ति इति मन्ये। गुरुपादाः सन्ति। सन्ति वा? सन्ति वा महोदयाः सन्ति? अस्माकम् आधारपुरुषाः। अस्मि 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 अग्रे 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 सारयन्तु। आम् अस्मि। इदानीं समयः सञ्जातः। सर्वेषां कृते धन्यवादान्। पाठदानं समाप्तमस्ति। एवम् अद्य अभ्यासं करिष्यन्ति छात्राः। बहु सम्यक् अस्ति। अत्र बहवः छात्राः बहवः छात्राश्च संस्कृतेन गीतं गायन्ति बहु सम्यक्। एक ऋषिका अस्ति बहु सम्यक् गायति। अन्यापि रीनापि अस्ति। तत्र वैशाखी मल्लिका अस्ति। मल्लिका भी बहु सम्यक् गायति। अद्य श्लोकपाठं कृतवती। एवं बहु सम्यक् अस्ति। सर्वेषां सर्वासां कृते धन्यवादान् ज्ञापयामः। इदानीं प्रार्थनां कुर्मः। समयः सञ्जातः। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति।